श्री सीतारामचन्द्राभ्यां नमः। अथ श्रीमद्वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे प्रथमः सर्गः। ततो रावणनीतायाः सीतायाः शत्रुकर्षणः इयेष पदमन्वेष्टुं चारणाचरिते पथि दुष्करं निष्प्रतिद्वन्द्वं चिकीर्षन् कर्मवानरः समुदग्रशिरोग्रीवो गवां पतिरिवा बभौ अथ वैदूर्यवर्णेषु शाद्वलेषु महाबलः धीरः सलिलकल्पेषु विचचार यथा सुखम् द्विजान् वित्रासयन् धीमानुरसा पादपान् हरन् मृगांश्च सुबहून् निघ्नन् प्रवृद्ध इव केसरी नीललोहितमाञ्जिष्ठपद्मवर्णैः सितासितैः स्वभावसिद्धैर्विमलैर्धातुभिः समलङ्कृतं कामरूपिभिराविष्टम् अभीक्ष्णं सपरिच्छदैः यक्षकिन्नरगन्धर्वैर्देवकल्पैः सपन्नगैः स तस्य गिरिवर्यस्य तलेनागवरायुते तिष्ठन् कपिवरस्तत्र ह्रदे नाग इवा बभौ स सूर्याय महेन्द्राय पवनाय स्वयंभुवे भूतेभ्यश्चाञ्जलिं कृत्वा चकारगमने मतिम् अञ्जलिं प्राङ्मुखं कुर्वन् पवनायात्मयोनये ततो हि ववृधे गन्तुं दक्षिणो दक्षिणां दिशं प्लवगप्रवरैर्दृष्टः प्लवने कृतनिश्चयः ववृधे रामवृद्ध्यर्थं समुद्र इव पर्वसु निष्प्रमाणशरीरः संलिलङ्घयिषुरर्णवं बाहुभ्यां पीडयामास चरणाभ्यां च पर्वतं स च चालाचलश्चाशु मुहूर्तं कपिपीडितः तरूणां पुष्पिताग्राणां सर्वं पुष्पमशातयत् तेन पादपमुक्तेन पुष्पौघेन सुगन्धिना सर्वतः संवृतः शैलो बभौ पुष्पमयो यथा तेन चोत्तमवीर्येण पीड्यमानः स पर्वतः सलिलं सम्प्रसुस्राव मदमत्त इव द्विपः पीड्यमानस्तु बलिना महेन्द्रस्तेन पर्वतः रीतिर्निर्वर्तयामास काञ्चनाञ्जनराजतीः मुमोच च शिलाः शैलो विशालाः समनशिलाः मध्यमेनार्चिषा जुष्टो धूमराजीरिवानलः हरिणा पीड्यमानेन पीड्यमानानि सर्वतः गुहाविष्टानि सत्त्वानि विनेदुर्विकृतैस्वरैः समहान् सत्त्वसन्नादः शैलपीडानिमित्तजः पृथिवीं पूरयामास दिशश्चोपवनानि च शिरोभिः पृतुभिर्नागा व्यक्तस्वस्तिकलक्षणैः वमन्तः पावकं घोरं ददंशुर्दशनैः शिलाः तास्तदा सविशदैर्दष्टाः कुपितैस्तैर्महाशिलाः जज्वलुः पावकोद्दीप्ता बिभिदुश्च सहस्रधा यानि त्वौषधजालानि तस्मिन् जातानि पर्वते विषघ्नान्यपि नागानां न शेकुः शमितुं विषं भिद्यतेयं गिरिर्भूतैरिति मत्वा तपस्विनः त्रस्ता विद्याधरास्तस्मादुत्पेतुस्त्रीगणैः सह पानभूमिगतं हित्वा हैममासवभाजनं पात्राणि च महार्हाणि करकांश्च हिरण्मयान् लेह्यानुच्चावचान् भक्ष्यान्
मांसानि विविधानि च आर्षभाणि च चर्माणि खड्गांश्च कनकत्स्वरून् कृतकण्ठगुणाक्षीभा रक्तमाल्यानुलेपनाः रक्ताक्षाः पुष्कराक्षाश्च गगनं प्रतिपेदिरे हारनूपुरकेयूर पारिहार्यधरा स्त्रियः विस्मिताः सस्मितास्तस्थुराकाशे रमणैः सह दर्शयन्तो महाविद्यां विद्याधरमहर्षयः सहितास्तस्थुराकाशे वीक्षांश्चक्रुश्च पर्वतं शुश्रुवुश्च तदा शब्दं ऋषीणां भावितात्मनां चारणानां च सिद्धानां स्थितानां विमलेम्बरे एष पर्वतसङ्काशो हनुमान् मारुतात्मजः तितीर्षति महावेगः समुद्रं वरुणालयं रामार्थं वानरार्थं च चिकीर्षन् कर्म दुष्करं समुद्रस्य परं पारं दुष्प्रापं प्राप्तुमिच्छति इति विद्याधरावाचः श्रुत्वा तेषां तपस्विनां तमप्रमेयं ददृशुः पर्वते वानरर्षभं दुधुवे च स रोमाणि चकम्पे चानलोपमः ननाद च महानादं सुमहानिवतो यदः आनुपूर्व्या च वृत्तं तल्लाङ्गूलं रोमभिश्चितम् उत्पतिष्यन् विचिक्षेप पक्षिराज इवोरगं तस्य लाङ्गूलमाविद्धमतिवेगस्य पृष्ठतः ददृशे गरुडेनेव ह्रियमाणो महोरगः बाहू संस्तम्भयामास महापरिघसन्निभौ आससादकपिक्कट्यां चरणौ सञ्चुकोच च संहृत्य च भुजौ श्रीमांस्तथैव च शिरोधरां तेजःसत्त्वं तथा वीर्यमाविवेश च वीर्यवान् मार्गमालोकयन् दूरादूर्ध्वप्रणिहितेक्षणः रुरोध हृदये प्राणानाकाशमवलोकयन् पद्भ्यां दृढमवस्थानं कृत्वा स कपिकुञ्जरः निकुच्य कर्णौ हनुमानुत्पतिष्यन्महाबलः वानरान् वानरश्रेष्ठ इदं वचनमब्रवीत् यथा राघवनिर्मुक्तः शरश्वसनविक्रमः गच्छेत्तद्वद्गमिष्यामि लङ्कां रावणपालितां न हि द्रक्ष्यामि यदि तां लङ्कायां जनकात्मजाम् अनेनैव हि वेगेन गमिष्यामि सुरालयं यदि भातृदिवे सीतां न द्रक्ष्यामि कृतश्रमः बद्ध्वा राक्षसराजानामानयिष्यामि रावणं सर्वथा कृतकार्योऽहमेष्यामि सह सीतया आनयिष्यामि वालङ्कां समुत्पाट्य स रावणाम् एवमुक्त्वा तु हनुमान् वानरो वानरोत्तमः उत्पपाताथ वेगेन वेगवान् विचारयन् सुपर्णमिव चात्मानं मेने स कपिकुञ्जरः समुत्पतति वेगात्तु वेगात्तेन गरोहिणः संहृत्य विडपान् सर्वान् समुत्पेतु समन्ततः समत्तको यष्टिभकान् पादपान् पुष्पशालिनः उद्वहन्नुरुवेगेन जगाम विमलेम्बरे उरुवेगोत्थिता वृक्षा मुहूर्तं कपिमन्वयुः प्रस्थितं दीर्घमध्वानं स्वबन्धुमिव बान्धवाः तमूरुवेगोन्मथिताः सालाश्चान्येन गोत्तमाः अनुजग्मुर्हनुमन्तं सैन्या इव महीपतिं
सपुष्पिताग्रैर्बहुभिः पादपैरन्वितः कपिः हनूमान् पर्वताकारो बभूवाद्भुतदर्शनः सारवन्तोऽथ ये वृक्षा न्यमज्जन् लवणाम्भसि भयादिव महेन्द्रस्य पर्वतावरुणालये सनानाकुसुमैकीर्णः कपिः साङ्कुरकोरकैः शुशुभे मेघसङ्काशः खद्योतैरिव पर्वतः विमुक्तास्तस्य वेगेन मुक्त्वा पुष्पाणि ते द्रुमाः व्यवशीर्यन्त सलिले निवृत्ताः सुहृदो यथा लघुत्वेनोपपन्नं तद्विचित्रं सागरे पतत् द्रुमाणां विविधं पुष्पं कपिवायुसमीरितं ताराचितमिवाकाशं प्रबभौ स महार्णवः पुष्पौघेन सुगन्धेन नानावर्णेन वानरः बभौ मेघ इवोद्यन्वै विद्युद्गणविभूषितः तस्य वेगसमुद्भूतैः पुष्पैस्तोयमदृश्यत ताराभिरिव रामाभिरुदिताभिरिवाम्बरम् तस्याम्बरगतौ बाहू ददृशा ते प्रसारितौ पर्वताग्राद्विनिष्क्रान्तौ पञ्चास्याविव पन्नगौ पिबन्निव बभौ चापि सोर्मिजालं महार्णवं पिपासुरिव चाकाशं ददृशे स महाकपिः तस्य विद्युत्प्रभाकारे वायुमार्गानुसारिणः नयने विप्रकाशे ते पर्वतस्थाविवानलौ पिङ्गे पिङ्गाक्षमुख्यस्य बृहती परिमण्डले चक्षुषी सम्प्रकाशे ते चन्द्रसूर्याविवस्थितौ मुखं नासिकया तस्य ताम्रया ताम्रमा बभौ सन्ध्यया समभिस्पृष्टं यथा स्यात् सूर्यमण्डलं लाङ्गूलं च समाविद्धं प्लवमानस्य शोभते अम्बरे वायुपुत्रस्य शक्रध्वज इवोच्छ्रितं लाङ्गूलचक्रो हनुमान् शुक्लदंष्ट्रोऽनिलात्मजः व्यरोचत महाप्राज्ञः परिवेशीव भास्करः स्फिग्देशेनातिताम्रेण रराजस महाकपिः महता दारितेनेव गिरिर्गैरिकधातुना तस्य वानरसिंहस्य प्लवमानस्य सागरं कक्षान्तरगतो वायुर्जीमूत इव गर्जति खे यथा निपतत्युल्कात्तरान्ताद्विनिसृता दृश्यते सानुबन्धा च तथा स कपिकुञ्जरः पतत्पतङ्गसङ्काशो व्यायतः शुशुभे कपिः प्रवृद्ध इव मातङ्गः कक्ष्यया बध्यमानया उपरिष्ठाचरीरेण छायया चावगाढया सागरे मारुताविष्टा नौरिवासीत्तदा कपिः यं यं देशं समुद्रस्य जगाम स महाकपिः स तु तस्याङ्गवेगेन सोन्माद इव लक्ष्यते सागरस्योर्मिजालानामुरसा शैलवर्ष्मणाम् अभिघ्नं स्तु महावेगः पुप्लुवे स महाकपिः कपिवातश्च बलवान् मेघवातश्च निर्गतः सागरं भीमनिर्ह्रादं कम्पयामास तुर्भृशम् विकर्षन्नूर्मिजालानि बृहन्ति लवणाम्बसि पुप्लुवे कपिशार्दूलो विकिरन्निव रोदसी मेरुमन्दारसङ्काशानुद्गतान् स महार्णवे अत्यक्रामन् महावेगस्तरङ्गान् गणयन्निव तस्य वेगसमुद्घुष्टं जलं स जलदं तदा अम्बरस्थं विबभ्राजे शरदभ्रमिपाततं तिमिनग्रझषाकूर्मा दृश्यन्ते विवृतास्तदा वस्त्रापकर्षणेनेव शरीराणि शरीरिणां क्रममाणं समीक्ष्याथ
भुजगाः सागरङ्गमाः व्योम्नीतं कपिशार्दूलं सुपर्णमिव मेनिरे दशयोजनविस्तीर्णा 30 योजनमायता छाया वानरसिंहस्य जवे चारुतराभवत् श्वेताभ्रघनराजीव वायुपुत्रानुगामिनी तस्य सा शुशुभे छाया पतिता लवणाम्भसि शुशुभे स महातेजा महाकायो महाकपिः वायुमार्गे निरालम्बे पक्षवानिव पर्वतः येनासौ याति बलवान् वेगेन कपिकुञ्जरः तेन मार्गेण सहसा द्रोणीकृत इवार्णवः आपाते पक्षिसङ्घानां पक्षिराज इव व्रजन् हनुमान् मेघजालानि प्रकर्षन्मारुतो यथा पाण्डुरारुणवर्णानि नीलमञ्जिष्ठकानि च कपिना कृष्यमाणानि महाभ्राणि चकाशिरे प्रविशन्नभ्रजालानि निष्पतंश्च पुनः पुनः प्रच्छन्नश्च प्रकाशश्च चन्द्रमा इव दृश्यते प्लवमानं तु तं दृष्ट्वा प्लवगं त्वरितं तदा ववृषुस्तत्र पुष्पाणि देवगन्धर्वचारणाः ततापनहितं सूर्यः प्लवन्तं वानरेश्वरं सिषेवे च तदा वायु रामकार्यार्थसिद्धये ऋषयस्तुष्टुवुश्चैनं प्लवमानं विहाय सा जगुश्च देवगन्धर्वाः प्रशंसन्तो वनौकसं नागाश्च तुष्टुवुर्यक्षा रक्षांसि विविधानि च प्रेक्ष्य सर्वे कपिवरं सहसा विगतक्लमं तस्मिन् प्लवगशार्दूले प्लवमाने हनूमति इक्ष्वाकुकुलमानार्थी चिन्तयामास सागरः साहाय्यं वानरेन्द्रस्य यदि नाहं हनूमतः करिष्यामि भविष्यामि सर्ववाच्यो विवक्षताम् अहमिक्ष्वाकुनाथेन सगरेण विवर्धितः इक्ष्वाकुसचिवश्चायं तन्नार्हत्यवसादितुं तथा मया विधातव्यं विश्रमेथ यथा कपिः शेषं च मयि विश्रान्तः सुखी सोऽतितरिष्यति इति कृत्वा मतिं साध्वीं समुद्रश्छन्नमम्भसि हिरण्यनाभं मैनाकम् उवाच गिरिसत्तमं त्वमिहासुरसङ्घानां देवराज्ञा महात्मना पातालनिलयानां हि परिघः सन्निवेशितः त्वमेषां ज्ञातवीर्याणां पुनरेवोत्पतिष्यतां पातालस्याप्रमेयस्य द्वारमावृत्य तिष्ठसि तिर्यगूर्ध्वमधश्चैव शक्तिस्ते शैलवर्धितुं तस्मात् संचोदयामि त्वामुत्तिष्ठ गिरिसत्तम स एष कपिशार्दूलस्त्वामुपर्येति वीर्यवान् हनूमान् रामकार्यार्थी भीमकर्मा खमाप्लुतः अस्य साह्यं मया कार्यम् इक्ष्वाकुकुलवर्तिनः मम इक्ष्वाकवः पूज्याः परं पूज्यतमास्तव कुरु साचिव्यमस्माकं ननः कार्यमतिक्रमेत् कर्तव्यम् अकृतं कार्यं सतां मन्युमुदीरयेत् सलिलादूर्ध्वमुत्तिष्ठ तिष्ठत्वेष कपिस्त्वयि अस्माकमतिथिश्चैव पूज्यश्च प्लवताम्बरः चामीकरमहानाभ देवगन्धर्वसेवित हनूमान्स्त्वयि विश्रान्तस्ततः शेषं गमिष्यति काकुत्स्थस्यानृशंस्यं च मैथिल्याश्च विवासनं श्रमं च प्लवगेन्द्रस्य समीक्ष्योत्थातुमर्हसि
हिरण्यगर्भो मैनाको निशम्य लवणाम्भसः उत्पपातजलात्तूर्णं महाद्रुमलतावृतः ससागरजलं भित्त्वा बभूवात्युच्छ्रितस्तदा यथा जलधरं भित्त्वा दीप्तरश्मिर्दिवाकरः स महात्मा मुहूर्तेन पर्वतः सलिलावृतः दर्शयामास शृङ्गाणि सागरेण नियोजितः शातकुम्भमयैः शृङ्गैः सकिन्नरमहोरगैः आदित्योदयसङ्काशैः उल्लिखद्भिरिवाम्बरं तस्य जाम्बूनदैः शृङ्गैः पर्वतस्य समुत्थितैः आकाशं शस्त्रसङ्काशम् अभवत् काञ्चनप्रभं जातरूपमयैः शृङ्गैर्भ्राजमानैर्महाप्रभैः आदित्यशतसङ्काशः सोऽभवद्गिरिसत्तमः समुत्थितमसङ्गेन हनूमानग्रतस्थितं मध्ये लवणतो यस्य विघ्नोऽयमिति निश्चितः सतमुच्छ्रितमत्यर्थं महावेगो महाकपिः उरसा पातयामास जीमूतमिव मारुतः सतदासादितस्तेन कपिना पर्वतोत्तमः बुद्ध्वा तस्य हरेर्वेगं जहर्ष च ननाद च तमाकाशगतं वीरमाकाशे समुपस्थितः प्रीतो हृष्टमना वाक्यमब्रवीत् पर्वतः कपिं मानुषं धारयन् रूपमात्मनः शिखरे स्थितः दुष्करं कृतवान् कर्म त्वमिदं वानरोत्तमा निपत्य मम शृङ्गेषु सुखं विश्रम्य गम्यतां राघवस्य कुले जातैरुदधिः परिवर्धितः स त्वां रामहिते युक्तं प्रत्यर्चयति सागरः कृते च प्रतिकर्तव्यमेष धर्म सनातनः सोऽयं तत्प्रतिकारार्थी त्वत्तः सम्मानमर्हति त्वन्निमित्तमनेनाहं बहुमानात् प्रचोदितः योजनानां शतं चापि कपिरेष खमाप्लुतः तव सानुषु विश्रान्तः शेषं प्रक्रमतामिति तिष्ठत्वं हरिशार्दूल मयि विश्रम्य गम्यतां तदिदं गन्धवत्स्वादु कन्दमूलफलं बहु तदास्वाद्य हरिश्रेष्ठ विश्रान्तोऽथ गमिष्यसि अस्माकमपि सम्बन्धः कपिमुख्य त्वयास्ति वै प्रख्यातस्त्रिषु लोकेषु महागुणपरिग्रहः वेगवन्तः प्लवन्तो ये प्लवगा मारुतात्मज तेषां मुख्यतमं मन्ये त्वामहं कपिकुञ्जर अतिथिः किल पूजार्हः प्राकृतोऽपि विजानता धर्मं जिज्ञासमानेन किं पुनर्यादृशो भवन् त्वं हि देववरिष्ठस्य मारुतस्य महात्मनः पुत्रस्तस्यैव वेगेन सदृशः कपिकुञ्जर पूजिते त्वयि धर्मज्ञे पूजां प्राप्नोति मारुतः तस्मात् त्वं पूजनीयो मे शृणु चाप्यत्र कारणं पूर्वं कृतयुगे तात पर्वताः पक्षिणो भवन् तेऽपि जग्मुर्दिशः सर्वा गरुडा इव वेगिनः ततस्तेषु प्रयातेषु देवसङ्घासहर्षिभिः भूतानि च भयं जग्मुस्तेषां पतनशङ्कया ततः क्रुद्धः सहस्राक्षः पर्वतानां शतक्रतुः पक्षांश्चिच्छेदवज्रेण ततः शतसहस्रशः स मामुपगतः क्रुद्धो वज्रमुद्यम्य देवराट् ततोऽहं सहसा क्षिप्तः श्वसनेन महात्मना अस्मिन् लवणतो ये च प्रक्षिप्तः प्लवगोत्तमा गुप्तपक्षः समग्रश्च ततः पित्राभिरक्षितः
ततोऽहं मानयामि त्वां मान्योऽसि मम मारुते त्वया ममैष सम्बन्धः कपिमुख्यमहागुणः अस्मिन्नेवं गते कार्ये सागरस्य ममैव च प्रीतिं प्रीतमनाः कर्तुं त्वमर्हसि महामते श्रमं मोक्षय पूजां च गृहाण हरिसत्तमा प्रीतिं च मम मान्यस्य प्रीतोऽस्मि तव दर्शनात् एवमुक्तः कपिश्रेष्ठस्तं नगोत्तममब्रवीत् प्रीतोऽस्मि कृतमातिथ्यं मन्युरेषोपनीयताम् त्वरते कार्यकालो मे अहश्चाप्यतिवर्तते प्रतिज्ञा च मया दत्ता न स्थातव्यमिहान्तरा इत्युक्त्वा पाणिना शैलमालभ्य हरिपुङ्गवः जगामाकाशमाविश्य वीर्यवान् प्रहसन्निव सप्रपर्वतसमुद्राभ्यां बहुमानादवेक्षितः पूजितश्चोपपन्नाभिराशीर्भिरभिनन्दितः अथोर्ध्वं दूरमागत्य हित्वा शैलमहार्णवौ पितुः पन्थानमासाद्य जगाम विमलेम्बरे भूयश्चोर्ध्वं गतिं प्राप्य गिरिं तमवलोकयन् वायुसूनुर्निरालम्बो जगाम कपिकुञ्जरः तद्वितीयं हनुमतो दृष्ट्वा कर्मसु दुष्करं प्रशशंसुः सर्वे सिद्धाश्च परमर्षयः देवताश्चाभवन् हृष्टास्तत्र स्थास्तस्य कर्मणा काञ्चनस्य सुनाभस्य सहस्राक्षश्च वासवः उवाच वचनं धीमान् परितोषात् स गद्गदं सुनाभं पर्वतश्रेष्ठं स्वयमेव शचीपतिः हिरण्यनाभशैलेन्द्र परितुष्टोऽस्मि ते भृशम् अभयं ते प्रयच्छामि गच्छ सौम्य यथा सुखं साह्यं कृतं ते सुमहद् विश्रान्तस्य हनूमतः क्रमतो योजनशतं निर्भयस्य भये सति रामस्यैष हितायैव यातिदाशरथे कपिः सत्क्रियां कुर्वता शक्त्या तोषितोऽस्मि दृढं त्वया स तत्प्रहर्षमलभद्विपुलं पर्वतोत्तमः देवतानां पतिं दृष्ट्वा परितुष्टं शतक्रतुं स वै दत्तवरशैलो बभूवावस्थितस्तदा हनूमांश्च मुहूर्तेन व्यतिचक्रामसागरम् ततो देवास गन्धर्वाः सिद्धाश्च परमर्षयः अब्रुवन् सूर्यसङ्काशां सुरसां नागमातरम् अयं वातात्मजः श्रीमान् प्लवते सागरोपरि हनूमान् नाम तस्य त्वं मुहूर्तं विघ्नमाचर राक्षसं रूपमास्थाय सुघोरं पर्वतोपमं दंष्ट्राकरालं पिङ्गाक्षं वक्त्रं कृत्वा नभस्पृशं बलमिच्छामहे ज्ञातुं भूयश्चास्य पराक्रमं त्वां विजेष्यत्युपायेन विषादं वा गमिष्यति एवमुक्ता तु सा देवी दैवतैरभिसत्कृता समुद्रमध्ये सुरसा बिभ्रति राक्षसं वपुः विकृतं च विरूपं च सर्वस्य च भयावहं प्लवमानं हनूमन्तमावृत्येदमुवाचः मम भक्ष्यः प्रदिष्टस्त्वम् ईश्वरैर्वानरर्षभ अहं त्वां भक्षयिष्यामि प्रविशेदं ममाननं वर एष पुरा दत्तो मम धात्रेति सत्वरा व्यादाय वक्त्रं विपुलं स्थिता सा मारुतेः पुरः एवमुक्तः सुरसया प्रहृष्टवदनो ब्रवीत् रामो दाशरथिर्नाम प्रविष्टो दण्डकावनं लक्ष्मणेन सह भ्रात्रा वैदेह्या चापि भार्यया अन्यकार्यविषक्तस्य बद्धवैरस्य राक्षसैः तस्य सीता हृता भार्या रावणेन यशस्विनी तस्याः सकाशं दूतोऽहं गमिष्ये रामशासनात् कर्तुमर्हसि रामस्य साह्यं विषयवा
निवासिनी अथवा मैथिलीं दृष्ट्वा रामं चाक्लिष्टकारिणम् आगमिष्यामि ते वक्त्रं सत्यं प्रतिशृणोमि ते एवमुक्ता हनुमता सुरसा कामरूपिणी अब्रवीन्नातिवर्तेन्मां कश्चिदेषवरो मम तं प्रयान्तं समुद्वीक्ष्य सुरसा वाक्यमब्रवीत् बलं जिज्ञासमाना सा नागमाता हनूमतः निविश्य वदनं मेद्य गन्तव्यं वानरोत्तमा वर एष पुरा दत्तो मम धात्रेति सत्वरा व्यादाय विपुलं वक्त्रं स्थिता सा मारुतेः पुरः एवमुक्तः सुरसया क्रुद्धो वानरपुङ्गवः अब्रवीकुरु वै वक्त्रं येन मां विषहिष्यसि इत्युक्त्वा सुरसां क्रुद्धो दशयोजनमायतां दशयोजनविस्तारो हनूमान् अभवत्तदा तं दृष्ट्वा मेघसङ्काशं दशयोजनमायतं चकार सुरसाप्यास्यं विंशद्योजनमायतं हनूमांस्तु ततः क्रुद्धस्त्रिंशद्योजनमायतः चकार सुरसा वक्त्रं 40 तथोच्छ्रितं बभूव हनुमान् वीरः 50 योजनोच्छ्रितः चकार सुरसा वक्त्रं 60 योजनमुच्छ्रितं तदैव हनुमान् वीरः 70 योजनोच्छ्रितः चकार सुरसा वक्त्रमशीतिं योजनोच्छ्रितं हनूमाननलप्रख्यो 90 योजनोच्छ्रितः चकार सुरसा वक्त्रं 100 योजनमायतं तद्दृष्ट्वा व्यादितं त्वास्यं वायुपुत्रः स बुद्धिमान् दीर्घजिह्वं सुरसया सुभीमं नरकोपमं स संक्षिप्यात्मनः कायं जीमूत इव मारुतिः तस्मिन् मुहूर्ते हनुमान् बभूवाङ्गुष्ठमात्रकः सोऽभिवत्याथ तद्वक्त्रं निष्पत्य च महाबलः अन्तरिक्षे स्थितः श्रीमानिदं वचनमब्रवीत् प्रविष्टोऽस्मि हि ते वक्त्रं दाक्षायणि नमोऽस्तु ते गमिष्ये तत्र वैदेही सत्यश्चासीद्वरस्तव तं दृष्ट्वा वदनान्मुक्तं चन्द्रं राहुमुखादिव अब्रवीत् सुरसा देवी स्वेन रूपेण वानरम् अर्थसिद्ध्यै हरिश्रेष्ठ गच्छ सौम्य यथा सुखं समानय च वैदेहीं राघवेण महात्मना तत्तृतीयं हनुमतो दृष्ट्वा कर्मसु दुष्करं साधु साध्विति भूतानि प्रशशंसुस्तदा हरिं ससागरमनाधृष्यमभ्येत्य वरुणालयं जगामाकाशमाविश्य वेगेन गरुडोपमः सेविते वारिधाराभिः पतगैश्च निषेविते चरिते कैशिकाचार्यैः ऐरावत निषेविते सिंहकुञ्जरशार्दूलपतगोरगवाहनैः विमानैः सम्पतद्भिश्च विमलैः समलङ्कृते वज्राशनिसमस्पर्शैः पावकैरिव शोभिते कृतपुण्यैर्महाभागैः स्वर्गजिद्भिरधिष्ठिते वहता हव्यमत्यन्तं सेविते चित्रभानुना ग्रहनक्षत्रचन्द्रार्कतारागणविभूषिते महर्षिगणगन्धर्व नागयक्षसमाकुले विविक्ते विमले विश्वे विश्वाव सुनिषेविते देवराजगजक्रान्ते चन्द्रसूर्यपथे शिवे विताने जीवलोकस्य वितते ब्रह्मनिर्मिते बहुशः सेविते वीरैर्विद्याधरगणैर्वृते जगाम वायुमार्गे च गरुत्मानिव मारुतिः हनूमान् मेघजालानि प्राकर्षन्मारुतो यथा कालागुरुसवर्णानि रक्तपीतसितानि च कपिना कृष्यमाणानि महाभ्राणि च काशिरे प्रविशन्नभ्रजालानि निष्पतंश्च पुनः पुनः
प्रावृषीन्दुरिवा भाति निष्पतन् प्रविशंस्तदा प्रदृश्यमानः सर्वत्र हनूमान् मारुतात्मजः भेजेम्बरं निरालम्बं पक्षयुक्तैवाद्रिराट् प्लवमाणं तु तं दृष्ट्वा सिंहिका नाम राक्षसी मनसा चिन्तयामास प्रवृद्धा कामरूपिणी अद्य दीर्घस्य कालस्य भविष्याम्यहमाशिता इदं मम महासत्त्वं चिरस्य वशमागतम् इति सञ्चिन्त्य मनसा छायामस्य समाक्षिपत् छायायां गृह्यमाणायां चिन्तयामास वानरः समाक्षिप्तोऽस्मि सहसा पङ्गूकृतपराक्रमः प्रतिलोमेन वातेन महानौरिव सागरे तिर्यगूर्ध्वमधश्चैव वीक्षमाणस्तदा कविः ददर्श स महासत्त्वमुत्थितं लवणाम्भसि तद्दृष्ट्वा चिन्तयामास मारुतिर्विकृताननां कपिराज्ञा यथा ख्यातं सत्त्वमद्भुतदर्शनं छायाग्राहि महावीर्यं तदिदं नात्र संशयः सतां बुद्ध्वार्थतत्त्वेन सिंहिकां मतिमान् कपिः व्यवर्धत महाकायः प्रावृषीव मलाहकः तस्य साकायमुद्वीक्ष्य वर्धमानं महाकपेः वक्त्रं प्रसारयामास पातालाम्बरसन्निभं घनराजीव गर्जन्ति वानरं समभिद्रवत् स ददर्श ततस्तस्य विकृतं सुमहन्मुखं कायमात्रं च मेधावी मर्माणि च महाकपिः स तस्य विकृते वक्त्रे वज्रसंहननः कपिः संक्षिप्य मुहुरात्मानं निपपात महाकपिः आस्ये तस्या निमज्जन्तं ददृशुः सिद्धचारणाः ग्रस्यमानं यथा चन्द्रं पूर्णं पर्वणि राहुणा ततस्तस्या नखैस्तीक्ष्णैर्मर्माण्युत्कृत्य वानरः उत्पपाताथ वेगेन मनः सम्पात विक्रमः तां तु दृष्ट्या च धृत्या च दाक्षिण्येन निपात्य सः कपिप्रवीरो वेगेन ववृधे पुनरात्मवान् हृतहृत्सा हनुमता पपात विधुराम्भसि स्वयंभुवैव हनुमान् सृष्टस्तस्या निपातने तां हतां वानरेणाशुपतिदां वीक्ष्य सिंहिकां भूतान्याकाशचारिणी तमूचुः प्लवगोत्तमं भीममद्य कृतं कर्म महत्सत्त्वं त्वया हतं साधयार्धमभिप्रेतमरिष्टं प्लवतां वर यस्य त्वेतानि चत्वारि वानरेन्द्र यथा तव धृतिर्दृष्टिर्मतिर्दाक्ष्यं सकर्मसु न सीदति स तैः सम्पूजितः पूज्यः प्रतिपन्नप्रयोजनैः जगामाकाशमाविश्य पन्नगाशनवत्कपिः प्रातभूयिष्टपारस्तु सर्वतः परिलोकयन् योजनानां शतस्यान्ते वानराजीं ददर्श सः ददर्श च पतन्नेव विविधद्रुमभूषितं द्वीपं शाखामृगश्रेष्ठो मलयोपवनानि च सागरं सागरानूपान् सागरानूपजान्द्रुमान् सागरस्य च पत्नीनां मुख्यानपि विलोकयत् स महामेघसङ्काशं समीक्ष्यात्मानमात्मवान् निरुन्धत्वमिवाकाशं चकारमतिमान्मतिं कायवृद्धिं प्रवेगं च मम दृष्ट्वैव राक्षसाः मयि कौतूहलं कुर्युरिति मेने महामतिः ततः शरीरं संक्षिप्य तन्महीधरसन्निभं पुनः प्रकृतिमापेदे वीतमोह इवात्मवान् तद्रूपमतिसंक्षिप्य हनूमान् प्रकृतौ स्थितः त्रीन् क्रमानिव विक्रम्य बलिवीर्यहरो हरिः स चारुणानाविधरूपधारी परं समासाध्य समुद्रतीरम्
परैरशक्यं प्रतिपन्नरूपं समीक्षितात्मा समवेक्षितार्थः ततः स लम्बस्य गिरे समृद्धे विचित्रकूटे निपपातकूटे सकेतकोद्दालकनारिकेले महाभ्रकूटप्रतिमो महात्मा ततस्तु सम्प्राप्य समुद्रतीरं समीक्ष्य लङ्कां गिरिवर्यमूर्ध्नि कपिस्तु तस्मिन् निपपातपर्वते विधूय रूपं व्यथयन् मृगद्विजान् ससागरं दानवपन्नगायुतं बलेन विक्रम्य महोर्मिमालिनं निपत्य तीरे च महोदधैस्तदा ददर्श लङ्काममरावतीमिव। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे प्रथमः सर्गः। जानकीकान्तस्मरणं जय जय राम राम। आञ्जनेयस्वामी की जय। सद्गुरुनाथ महाराज की जय। अथ श्रीमद्वाल्मीकीय रामायणे सुन्दरकाण्डे द्वितीयः सर्गः। ससागरं मनाधृष्यमतिक्रम्य महाबलः त्रिकूटस्य तटे लङ्कां स्थितः स्वस्थो ददर्शः ततः पादपमुक्तेन पुष्पवर्षेण वीर्यवान् अभिवृष्टस्ततस्तत्र बभौ पुष्पमयो हरिः योजनानां शतं श्रीमान् स्तीर्त्वाप्युत्तमविक्रमः अनिश्वसन् कपिस्तत्र न ग्लानिम् अधिगच्छति शतान्यहं योजनानां क्रमेयं सुबहून्यपि किं पुनः सागरस्यान्तं सङ्ख्यातं शतयोजनं स तु वीर्यवतां श्रेष्ठः प्लवतामपि चोत्तमः जगाम वेगवान् लङ्कां लङ्घयित्वा महोदधिं शाद्बलानि च नीलानि गन्धवन्ति वनानि च मधुमन्ति च मध्येन जगामनगवन्ति च शैलांश्च तरुसञ्छन्नान् वनराजीश्च पुष्पिताः अभिचक्राम तेजस्वी हनूमान् प्लवगर्षभः स तस्मिन्नचले तिष्ठन् वनान्युपवनानि च स नगाग्रे स्थितां लङ्कां ददर्श पवनात्मजः सरलान् कर्णिकारांश्च खर्जूरांश्च सुपुष्पितान् प्रियालान् मुचुलिन्दांश्च कुटजान् केतकानपि प्रियङ्गून् गन्धपूर्णांश्च नीपान् सप्तश्छदांस्तथा असनान् कोविदारांश्च करवीरांश्च पुष्पितान् पुष्पभारनिबद्धांश्च तथा मुकुलितानपि पादपान् विहगाकीर्णान् पवनाधूतमस्तकान् हंसकारण्डवाकीर्णा वापीः पद्मोत्पलावृताः आक्रीडान् विविधान् रम्यान् विविधांश्च जलाशयान् सन्ततान् विविधैर्वृक्षैर्सर्वर्तुफलपुष्पितैः उद्यानानि च रम्याणि ददर्श कपिकुञ्जरः समासाद्य च लक्ष्मीवान् लङ्कां रावणपालितां परिखाभिः सपद्माभिः सोत्पलाभिरलङ्कृतां सीतापहरणात्तेन रावणेन सुरक्षितां समन्ताद्विचरद्भिश्च राक्षसैरुग्रधन्वभिः काञ्चनेनावृतां रम्यां प्राकारेण महापुरीं गृहैश्च गिरिसङ्काशैः शारदाम्बुदसन्निभैः पाण्डुराभिः प्रतोलीभिः उच्चाभिरभिसंवृताम् अट्टालकशताकीर्णां पताकाध्वजशोभितां तोरणैर्काञ्चनैर्दिव्यैर्लतापङ्क्तिविराजितैः ददर्श हनुमान् लङ्कां देवो देवपुरीमिव गिरिमूर्ध्नि स्थितां लङ्कां पाण्डुरैर्भवनैः शुभैः
ददर्श स कपिः श्रीमान् पुरीमाकाशगामिव पालितां राक्षसेन्द्रेण निर्मितां विश्वकर्मणा प्लवमानामिवाकाशे ददर्श हनुमान् कपिः वप्रप्राकारजघनां विपुलां भुवनाम्बरां शतघ्नीशूलकेशान्तामट्टालकावतंसकां मनसेव कृतां लङ्कां निर्मितां विश्वकर्मणा द्वारमुत्तरमासाद्य चिन्तयामास वानरः कैलासनिलय प्रख्यं मालिकन्तमिवाम्बरं ध्रियमाणमिवाकाशम् उच्छ्रितैर्भवनोत्तमैः सम्पूर्णा राक्षसैर्घोरैः नागैर्भोगवतीमिव अचिन्त्यां सुकृतां स्पष्टां कुबेराध्युषितां पुरा दंष्ट्राभिर्बहुभिः शूरैः शूलपट्टिशपाणिभिः रक्षितां राक्षसैर्घोरैः गुहामाशीविषैरिव तस्याश्च महतीं गुप्तिं सागरं च निरीक्ष्य सः रावणं च रिपुं घोरं चिन्तयामास वानरः आगत्यापीह हरयो भविष्यन्ति निरर्थकाः न हि युद्धेन वै लङ्का शक्या जेतुं सुरैरपि इमां त्वविषमां लङ्कां दुर्गां रावणपालितां प्राप्यापि सुमहाबाहुः किं करिष्यति राघवः अवकाशो न साम्नस्तु राक्षसेष्वभिगम्यते न दानस्य न भेदस्य नैव युद्धस्य दृश्यते चतुर्णामेव हि गतिर्वानराणां तरस्विनां वालिपुत्रस्य नीलस्य मम राज्ञश्च धीमतः यावज्जानामि वैदेहीं यदि जीवति वानवा तत्रैव चिन्तयिष्यामि दृष्ट्वा तां जनकात्मजां ततः स चिन्तयामास मुहूर्तं कपिकुञ्जरः गिरे शृङ्गे स्थितस्तस्मिन् रामस्याभ्युदयं ततः अनेन रूपेण मया न शक्या रक्षसां पुरी प्रवेष्टुं राक्षसैर्गुप्ता क्रूरैर्बलसमन्वितैः महौजसो महावीर्या बलवन्तश्च राक्षसाः वञ्चनीया मया सर्वे जानकीं परिमार्गता लक्ष्यालक्ष्येण रूपेण रात्रौ लङ्कापुरी मया प्राप्तकालं प्रवेष्टुं मे कृत्यं साधयितुं महत् तां पुरीं तादृशीं दृष्ट्वा दुराधर्षां सुरासुरैः हनुमांश्चिन्तयामास विनिश्वस्य मुहुर्मुहुः केनोपायेन पश्येयं मैथिलीं जनकात्मजाम् अदृष्टो राक्षसेन्द्रेण रावणेन दुरात्मना न विनश्येत् कथं कार्यं रामस्य विदितात्मनः एकामेकस्तु पश्येयं रहिते जनकात्मजां भूताश्चार्था विनश्यन्ति देशकालविरोधिताः विक्लवं दूतमासाद्य तमः सूर्योदये यथा अर्थानर्थान्तरे बुद्धिर्निश्चितापि न शोभते घातयन्तीह कार्याणि दूताः पण्डितमानिनः न विनश्येत् कथं कार्यं वैक्लव्यं न कथं भवेत् लङ्घनं च समुद्रस्य कथं नु न भवेद्वृथा मयि दृष्टे तु रक्षोभिरामस्य विदितात्मनः भवेद्व्यर्थमिदं कार्यं रावणानर्थमिच्छतः न हि शक्यं क्वचित् स्थातुम् अविज्ञातेन राक्षसैः अपि राक्षसरूपेण किमुतान्येन केनचित् वायुरप्यत्र नाज्ञातश्चरेदिति मतिर्मम न ह्यत्र विदितं किञ्चिद् रक्षसां भीमकर्मणाम् इहाहं यदि तिष्ठामि स्वेन रूपेण संवृतः विनाशयमुपास्यामि भर्तुरर्थश्च हास्यति तदहं स्वेन रूपेण रजन्यां ह्रस्वतां गतः लङ्काम् अभिपतिष्यामि राघवस्या
इष्टार्थसिद्धये रावणस्य पुरीं रात्रौ प्रविश्य सुदुरासदां प्रविश्य भवनं सर्वं द्रक्ष्यामि जनकात्मजाम् इति निश्चित्य हनुमान् सूर्यस्यास्तमयं कपिः आचकाङ्क्षे तदा वीरो वैदेह्यादर्शनोत्सुकः सूर्ये चास्तं गते रात्रौ देहं संक्षिप्य मारुतिः वृषदंशकमात्रोक्त बभूवाद्भुतदर्शनः प्रदोषकाले हनुमान्स्तूर्णमुत्पत्य वीर्यवान् प्रविवेश पुरीं रम्यां प्रविभक्तमहापथां प्रासादमालाविततां स्तम्भैकाञ्चनसन्निभैः शातकुम्भनिभैर्जालैः गन्धर्वनगरोपमां सप्तभौमाष्टभौमैश्च सददर्श महापुरीं तलैः स्फटिकसङ्कीर्णैः कार्तस्वरविभूषितैः वैदूर्यमणिचित्रैश्च मुक्ताजालविभूषितैः तैस्तैः शुशुभिरेतानि भवनान्यत्र रक्षसां काञ्चनानि विचित्राणि तोरणानि च रक्षसां लङ्कामुद्योतयामासुः सर्वतः समलङ्कृताम् अचिन्त्यामद्भुताकारां दृष्ट्वा लङ्कां महाकपिः आसीद्विषण्णो हृष्टश्च वैदेह्या दर्शनोत्सुकः स पाण्डुराविद्धविमानमालिनीं महार्हजाम्बूनदजालतोरणां यशस्विनीं रावणबाहुपालितां क्षपाचरैर्भीमबलैः सुपालितां चन्द्रोऽपि साचिव्यमिवास्य कुर्वंस्तारागणैः मध्यगतो विराजन् ज्योत्स्नावितानेन वितत्य लोकानुत्तिष्ठतेनेकसहस्ररश्मिः शङ्खप्रभं क्षीरमृणालवर्णमुद्गच्छमानं व्यवभासमानं ददर्श चन्द्रं स कपिप्रवीरः पोप्लूयमानं सरसीवहंसम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीयादिकाव्ये सुन्दरकाण्डे द्वितीयः सर्गः। जानकीकान्तस्मरणं जय जय राम राम। आञ्जनेयस्वामी की जय। सद्गुरुनाथ महाराज की जय। अथ तृतीयः सर्गः। सलम्बशिखरे लम्बे लम्बतो यदसन्निभे सत्त्वमास्थाय मेधावी हनुमान् मारुतात्मजः निशिलङ्कां महासत्त्वो विवेशकपिकुञ्जरः रम्यकाननतोयाढ्यां पुरीं रावणपालितां शारदाम्बुधर प्रख्यैः भुवनैरुपशोभिताम् सागरोपमनिर्घोषां सागरानिलसेवितां सुपुष्टबलसम्पुष्टां यथैव विटपावतीं चारुतोरण निर्यूहां पाण्डुरद्वारतोरणां भुजगाचरितां गुप्तां शुभां भोगवतीमिव तां सविद्युद्घनाकीर्णां ज्योतिर्गणनिषेवितां चण्डमारुतनिर्ह्रादां यथा चाप्यमरावतीं शातकुम्भेन महता प्राकारेणाभिसंवृतां किङ्किणीजालघोषाभिः पताकाभिरलङ्कृताम् आसाद्य सहसा हृष्टः प्राकारमभिपेदिवान् विस्मयाविष्टहृदयः पुरीमालोक्य सर्वतः जाम्बूनदमयैर्द्वारैर्वैदूर्यकृतवेदिकैः वज्रस्फटिकमुक्ताभिर्मणिकुक्टिमभूषितैः तप्तहाटकनिर्यूहैः राजतां मलपाण्डुरैः वैदूर्यकृतसोपानैः स्फाटिकान्तरपांसुभिः चारुसञ्जवनोपेतैः खमिवोत्पतितैः शुभैः क्रौञ्चबर्हिणसङ्घुष्टैराजहंसनिषेवितैः तूर्याभरणनिर्घोषैः सर्वतः परिनादितां वस्वोकसारप्रतिमां समीक्ष्य नगरीं ततः
खमिवोत्पतितां लङ्कां जहर्ष हनुमान् कपिः तां समीक्ष्य पुरीं लङ्कां राक्षसाधिपते शुभाम् अनुत्तमां वृद्धिमतीं चिन्तयामास वीर्यवान् नेयमन्येन नगरी शक्या धर्षयितुं बलात् रक्षिता रावणबलैरुद्यतायुधपाणिभिः कुमुदाङ्गदयोर्वापि सुषेणस्य महाकपेः प्रसिद्धेयं भवेद्भूमिः मैन्दद्विविदयोरपि विवस्वतस्तनूजस्य हरेश्च कुशपर्वणः वृक्षस्य कपिमुख्यस्य मम चैव गतिर्भवेत् समीक्ष्य च महाबाहो राघवस्य पराक्रमं लक्ष्मणस्य च विक्रान्तम् अभवत् प्रीतिमान् कपिः तां रत्नवसनोपेतां घोष्टागारावतंसिकां यन्त्रागारस्तनीमृद्धां प्रमदामिव भूषितां तां नष्टतिमिरां दीपैः भास्वरैश्च महाग्रहैः नगरीं राक्षसीन्द्रस्य स ददर्श महाकपिः अथ सा हरिशार्दूलं प्रविशन्तं महाकपिं नगरी स्वेन रूपेण ददर्श पवनात्मजं सा तं हरिवरं दृष्ट्वा लङ्कारावणपालिता स्वयमेवोत्थिता तत्र विकृताननदर्शना पुरस्तात् तस्य वीरस्य वायुसूनोरतिष्ठत मुञ्चमाना महानादमब्रवीत् पवनात्मजं कस्त्वं केन च कार्येण इह प्राप्तो वनालय कथयस्वेह यत्तत्त्वं यावत् प्राणाधरन्ति ते न शक्यं खल्वियं लङ्का प्रवेष्टुं वानरत्वया रक्षिता रावणबलैरभिगुप्ता समन्ततः अथ तामब्रवीद्वीरो हनुमानग्रतस्थितां कथयिष्यामि तत्तत्त्वं यन्मां त्वं परिपृच्छसे का त्वं विरूपनयना पुरद्वारेव तिष्ठसे किमर्थं चापि मां क्रोधान्निर्भर्त्सयसि दारुणे हनुमद्वचनं श्रुत्वा लङ्का सा कामरूपिणी उवाच वचनं क्रुद्धा परुषं पवनात्मजम् अहं राक्षसराजस्य रावणस्य महात्मनः आज्ञाप्रतीक्षा दुर्धर्ष रक्षामि नगरीमिमां न शक्यं मामवज्ञाय प्रवेष्टुं नगरीमिमाम् अद्य प्राणैः परित्यक्तस्वप्स्यसे निहतो मया अहं हि नगरी लङ्का स्वयमेव प्लवङ्गमां सर्वतः परिरक्षामि यतस्ते कथितं मया लङ्काया वचनं श्रुत्वा हनुमान् मारुतात्मजः यत्नवान् स हरिश्रेष्ठः स्थितः शैल इवापरः स तां स्त्रीरूपविकृतां दृष्ट्वा वानरपुङ्गवः आबभाषेथ मेधावी सत्त्ववान् प्लवगर्षभः द्रक्ष्यामि नगरीं लङ्कां साट्टप्राकारतोरणाम् इत्यर्थमिह सम्प्राप्तः परं कौतूहलं हि मे वनान्युपवनानीह लङ्कायाः काननानि च सर्वतो गृहमुख्यानि द्रष्टुमागमनं हि मे तस्य तद्वचनं श्रुत्वा लङ्का सा कामरूपिणी भूय एव पुनर्वाक्यं बभाषे परुषाक्षरं मामनिर्जित्य दुर्बुद्धे राक्षसेश्वरपालितां न शक्यं ह्यद्यते द्रष्टुं पुरीयं वानराधमां ततः स हरिशार्दूलस्तामुवाच निशाचरीं दृष्ट्वा पुरीमिमां भद्रे पुनर्यास्ये यथा गतं ततः कृत्वा महानादं सा वै लङ्का भयङ्करं तलेन वानरश्रेष्ठं ताडयामास वेगिता ततः स हरिशार्दूलो लङ्कया ताडितो भृशं ननादसु महानादं वीर्यवान् मारुतात्मजः
ततः संवर्तयामास वामहस्तस्य सोऽङ्गुलिः मुष्टिनाभिजगानैनां हनुमान् क्रोधमूर्च्छितः स्त्री चेति मन्यमानेन नातिक्रोधः स्वयं कृतः साधु तेन प्रहारेण विह्वलाङ्गी निशाचरी पपात सहसा भूमौ विकृताननदर्शना ततस्तु हनुमान् वीरस्तां दृष्ट्वा विनिपातितां कृपां चकार तेजस्वी मन्यमानस्त्रियं च ताम् ततो वै भृशमुद्विग्ना लङ्का सा गद्गदाक्षरम् उवाच गर्वितं वाक्यं हनुमन्तं प्लवङ्गमं प्रसीदसु महाबाहो त्रायस्व हरिसत्तम समये सौम्य तिष्ठन्ति सत्त्ववन्तो महाबलाः अहं तु नगरी लङ्का स्वयमेव प्लवङ्गम निर्जिताहं त्वया वीर विक्रमेण महाबल इदं च तथ्यं शृणु मे ब्रुवन्त्या वै हरीश्वर स्वयं भुवा दत्तं वरदानं यथा मम यदा त्वां वानरः कश्चिद्विक्रमाद्वशमानयेत् तदा त्वया हि विज्ञेयं रक्षसां भयमागतां स हि मे समयः सौम्य प्राप्तोऽद्य तव दर्शनात् स्वयं भूविहितः सत्यो न तस्यास्ति व्यतिक्रमः सीतानिमित्तं राज्ञस्तु रावणस्य दुरात्मनः रक्षसां चैव सर्वेषां विनाशः समुपागतः तत्प्रविश्य हरिश्रेष्ठ पुरीं रावणपालितां विधत्स्व सर्वकार्याणि यानि यानीह वाञ्छसि प्रविश्य शापोपहतां हरीश्वर पुरीं शुभां राक्षसमुख्यपालितां यदृच्छया त्वं जनकात्मजां सति विमार्ग सर्वत्र गतो यथा सुखम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे तृतीयः सर्गः। जानकीकान्तस्मरणं जय जय राम राम आञ्जनेयस्वामी की जय सद्गुरुनाथ महाराज की जय। अथ चतुर्थः सर्गः। स निर्जित्य पुरीं लङ्कां श्रेष्ठां तां कामरूपिणीं विक्रमेण महातेजा हनुमान् कपिसत्तमः अद्वारेण महावीर्यः प्राकारमवपुप्लुवे निशिलङ्कां महासत्त्वो विवेश कपिकुञ्जरः प्रविश्य नगरीं लङ्कां कपिराजहितङ्करः चक्रेथ पादं सव्यं च शत्रूणां सतुमूर्धनि प्रविष्टः सत्त्वसम्पन्नो निशायां मारुतात्मजः स महापथमास्थाय मुक्तपुष्पविराजितं ततस्तु तां पुरीं लङ्कां रम्यामभिययौ कपिः हसितोत्कृष्टनिनदैः तूर्यघोषपुरस्कृतैः वज्राङ्कुशनिकाशैश्च वज्रजालविभूषितैः गृहमेधैः पुरीरम्या बभासे द्यौरिवाम्बुदैः प्रजज्वाल तदा लङ्कारक्षो गणगृहैः शुभैः सीताभ्रसदृशैश्चित्रैः पद्मस्वस्तिकसंस्थितैः वर्धमानगृहैश्चापि सर्वत सुविभूषितैः तां चित्रमाल्याभरणां कपिराजहितङ्करः राघवार्थे चरन् श्रीमान् ददर्श च ननन्द च भवनाद्भवनं गच्छन् ददर्श कपिकुञ्जरः विविधाकृतिरूपाणि भवनानि ततस्ततः शुश्रावरुचिरं गीतं त्रिस्थानस्वरभूषितं स्त्रीणां मदनविद्धानां दिवि चाप्सरसामिव शुश्रावकाञ्चीनिनदं नूपुराणां च निस्वनं सोपाननिनदांश्चापि भवनेषु महात्मनाम् आस्फोटितनिनादांश्च
चक्ष्वेडितांश्च ततस्ततः शुश्रावजपतां तत्र मन्त्रान् रक्षो गृहेषु वै स्वाध्यायनिरतांश्चैव यातु धानान् ददर्श सः रावणस्त्वया संयुक्तान् गर्जतो राक्षसानपि राजमार्गं समावृत्य स्थितं रक्षो गणं महत् ददर्श मध्यमे गुल्मे राक्षसस्य चरान् बहून् दीक्षितान् जटिलान् मुण्डान् गोजिनाम्बरवाससः दर्भमुष्टिप्रहरणानग्निकुण्डायुधांस्तथा कूटमुद्गरपाणींश्च दण्डायुधधरानपि एकाक्षाणेकवर्णांश्च लम्बोदरपयोधरान् करालान् भुग्नवक्त्रांश्च विकटान् वामनांस्तथा धन्विनः खड्गिनश्चैव शतघ्नीमुसलायुधान् परिगोत्तमहस्तांश्च विचित्रकवचोज्ज्वलान् नातिस्थूलान् नातिकृशान् नातिदीर्घाति ह्रस्वकान् नातिगौरान् नातिकृष्णान् नातिकुब्जान्न वामनान् विरूपान् बहुरूपांश्च सुरूपांश्च सुवर्चसः ध्वजिनः पताकिनश्चैव ददर्श विविधायुधान् शक्तिवृक्षायुधांश्चैव पट्टिशासनिधारिणः क्षेपणीपाशहस्तांश्च ददर्श स महाकपिः स्रग्विणस्त्वनुलिप्तांश्च वराभरणभूषितान् नानावेषसमायुक्तान् रथास्वैरचरान् बहून् तीक्ष्णशूलधरांश्चैव वज्रिणश्च महाबलान् शतसाहस्रमव्यग्रं मारक्षं मध्यमं कपिः रक्षोऽधिपतिनिर्दिष्टं ददर्शान्तः पुराग्रतः स तदा तद्गृहं दृष्ट्वा महाहाटकतोरणं राक्षसेन्द्रस्य विख्यातं मद्रिमूर्ध्नि प्रतिष्ठितं पुण्डरीकावतंसाभिः परिकाभिः समावृतं प्राकारवृतमत्यन्तं ददर्श स महाकपिः त्रिविष्टपनिभं दिव्यं दिव्यनादविनादितं वाजिह्रेषितसङ्घुष्टं नादितं भूषणैस्तथा रथैर्यानैर्विमानैश्च तथा हयगजैः शुभैः वारणैश्च चतुर्दन्तैः श्वेताभ्रणिचयोपमैः भूषितैरुचिरद्वारं मत्तैश्च मृगपक्षिभिः रक्षितं सुमहावीर्यैर्यातु धानैः सहस्रशः राक्षसाधिपतेर्गुप्तमाविवेश गृहं कपिः स हेमजाम्बूनदचक्रवालं महार्हमुक्तामणिभूषितान्तं परार्घ्यकाला गुरुचन्दनार्हं स रावणान्तः पुरमाविवेश इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे चतुर्थः सर्गः जानकीकान्तस्मरणं जय जय राम राम आञ्जनेयस्वामी की जय सद्गुरुनाथ महाराज की जय। अथ पञ्चमः सर्गः ततः समध्यङ्गतमं शुमन्तं ज्योत्स्नावितानं मुहुरुद्वमन्तं ददर्श धीमान् भुवि भानुमन्तं गोष्ठे वृषं मत्तमिव भ्रमन्तं लोकस्य पापानि विनाशयन्तं महोदधिं चापि समेधयन्तं भूतानि सर्वाणि विराजयन्तं ददर्श शीतांशुमथाभियान्तं या भाति लक्ष्मीर्भुवि मन्दरस्था यथा प्रदोषेषु च सागरस्था तथैव तोयेषु च पुष्करस्था रराजसा चारुनिशाकरस्था हंसो यथा राजतपुञ्जरस्थः सिंहो यथा मन्दरकन्दरस्थः वीरो यथा गर्वितकुञ्जरस्थः चन्द्रोऽपि बभ्राज तथाम्बरस्थः स्थितः ककुद्मानिव तीक्ष्णशृङ्गो महाचलश्वेतैवोर्ध्वशृङ्गः हस्तीव जाम्बूनदबद्धशृङ्गो विभाति चन्द्रः परिपूर्णशृङ्गः विनष्टशीताम्बुदशारपङ्को
महाग्रहग्राह विनष्टपङ्कः प्रकाशलक्ष्म्याश्रयनिर्मलाङ्को रराजचन्द्रो भगवान् शशाङ्कः शिलातलं प्राप्य यथा मृगेन्द्रो महारणं प्राप्य यथा गजेन्द्रः राज्यं समासाद्य यथा नरेन्द्रस्तथा प्रकाशो विरराज चन्द्रः प्रकाशचन्द्रोदय नष्टदोषः प्रवृद्धरक्षः पिशिताशदोषः रामाभिरामेरितचित्तदोषः स्वर्गप्रकाशो भगवान् प्रदोषः तन्त्रीस्वराः कर्णसुखाः प्रवृत्ताः स्वपन्तिनार्यः पतिभिः सुवृत्ताः नक्तं चराश्चापि तथा प्रवृत्ता विहर्तुमत्यद्भुतरौद्रवृत्ताः मत्तप्रमत्तानि समाकुलानि रताश्वभद्रासनसङ्कुलानि वीरश्रिया चापि समाकुलानि ददर्श धीमांसकपिक्कुलानि परस्परं चाधिकमाक्षिपन्ति भुजांश्च पीनानधिविक्षिपन्ति मत्तप्रलापानधिविक्षिपन्ति मत्तानि चान्योन्यमधिक्षिपन्ति रक्षांसि वक्षांसि च विक्षिपन्ति गात्राणि कान्तासु च विक्षिपन्ति रूपाणि चित्राणि च विक्षिपन्ति दृढानि चापानि च विक्षिपन्ति ददर्श कान्ताश्च समालभन्त्यस्तथा परास्तत्र पुनः स्वपन्त्यः सरूपवक्त्राश्च तथा हसन्त्यः क्रुद्धाः पराश्चापि विनिश्वसन्त्यः महागजैश्चापि तथा नदद्भिः सुपूजितैश्चापि तथा सुसद्भिः रराजवीरैश्च विनिश्वसद्भिः ह्रदा भुजङ्गैरिव निश्वसद्भिः बुद्धिप्रधानान् रुचिराभिधानान् संश्रद्धधानान् जगतः प्रधानान् नानाविधानान् रुचिराभिधानान् ददर्श तस्यां पुरि यातुधानान् ननन्ददृष्ट्वा स च तां सुरूपान् नानागुणानात्मगुणानुरूपान् विद्योतमानान् स च तान् सुरूपान् ददर्श कांश्चिच्च पुनर्विरूपान् ततो वरार्हा सुविशुद्धभावाः तेषां स्त्रियस्तत्र महानुभावाः प्रियेषु पानेषु च सक्तभावा ददर्श तारा इव सुस्वभावाः स्त्रियो ज्वलन्ती स्त्रपयोपगूढा निशीथकाले रमणोपगूढाः ददर्श काश्चित् प्रमदोपगूढा यथा विहङ्गा विहगोपगूढाः अन्याः पुनर्हर्म्यतलोपविष्टास्तत्र प्रियाङ्केषु सुखोपविष्टाः भर्तुः पराधर्मपरा निविष्टा ददर्श धीमान् मदनोपविष्टाः अप्रावृताः काञ्चन राजिवर्णाः काश्चित् परार्घ्यास्तपनीयवर्णाः पुनश्च काश्चिच्छ श्लक्ष्मवर्णाः कान्तप्रहीणा रुचिराङ्गवर्णाः ततः प्रियान् प्राप्य मनोभिरामान् सुप्रीतियुक्ताः सुमनोभिरामाः गृहेषु हृष्टाः परमाभिरामा हरिप्रवीरः स ददर्श रामाः चन्द्रप्रकाशाश्च हि वक्त्रमाला वक्रासु पक्ष्माश्च सुनेत्रमालाः विभूषणानां च ददर्शमालाः शतह्रदानामिव चारुमालाः न त्वेव सीतां परमाभिजातां पथि स्थिते राजकुले प्रजातां लतां प्रफुल्लामिव साधुजातां ददर्श तन्वीं मनसाभिजातां सनातने वर्त्मनि संनिविष्टां रामेक्षणीं तां मदनाभिविष्टां भर्तुर्मनः श्रीमदनुप्रविष्टां स्त्रीभ्यः पराभ्यश्च सदा विशिष्टाम् उष्णार्दितां सानुसृतास्रकण्ठीं पुरावरार्होत्तमनिष्ककण्ठीं सुजातपक्ष्मामभिरक्तकण्ठीं वने प्रनृत्तामिव नीलकण्ठीम् अव्यक्तरेखामिव चन्द्रलेखां
पां सुप्रदिग्धामिव हेमरेखां क्षतप्ररूढामिव वर्णरेखां वायुप्रभुग्नामिव मेघरेखां सीतामपश्यन्मनुजेश्वरस्य रामस्य पत्नीं वदतां वरस्य बभूव दुःखोपहतश्चिरस्य प्लवङ्गमो मन्द इवाचिरस्य। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे पञ्चमः सर्गः। जानकीकान्तस्मरणं। जय जय राम राम आञ्जनेयस्वामी की जय। सद्गुरुनाथ महाराज की जय। अथ षष्ठः सर्गः। सनिकामं विमानेषु विचरन् कामरूपधृक् विचचार कपिर्लङ्कां लाघवेन समन्वितः आससाद च लक्ष्मीवान् राक्षसेन्द्रनिवेशनं प्राकारेणार्कवर्णेन भास्वरेणाभिसंवृतं रक्षितं राक्षसैर्भीमैः सिंहैरिव महद्वनं समीक्षमाणो भवनं चकाशे कपिकुञ्जरः रूप्यकोपहितैश्चित्रैः तोरणैर्हेमभूषणैः विचित्राभिश्च कक्ष्याभिर्द्वारैश्च रुचिरैर्वृतं गजास्थितैर्महामात्रैः शूरैश्च विगतश्रमैः उपस्थितमसंहायैर्हयैः स्यन्दनयायिभिः सिंहव्याघ्रतनुत्राणैः दान्तकाञ्चनराजतीः घोषवद्भिर्विचित्रैश्च सदा विचरितं रथैः बहुरत्नसमाकीर्णं परार्घ्यासनभूषितं महारथसमावापं महारथमहासनं दृश्यैश्च परमोदारैस्तैस्तैश्च मृगपक्षिभिः विविधैर्बहुसाहस्रैः परिपूर्णं समन्ततः विनीतैरन्तपालैश्च रक्षोभिश्च सुरक्षितं मुख्याभिश्च वरस्त्रीभिः परिपूर्णं समन्ततः मुदितप्रमदारत्नं राक्षसेन्द्रनिवेशनं वराभरणसम्भ्रादैः समुद्रस्वननिस्वनं तद्राजगुणसम्पन्नं मुख्यैश्च वरचन्दनैः महाजनसमाकीर्णं सिंहैरिव महद्वनं भेरीमृदङ्गाभिरुतं शङ्खघोषविनादितं नित्यार्चितं पर्वसुतं पूजितं राक्षसैः सदा समुद्रमिव गम्भीरं समुद्रसमनिस्वनं महात्मनो महद्वेश्म महारत्नपरिच्छदं महारत्नसमाकीर्णं ददर्श स महाकपिः विराजमानं वपुषा गजाश्वरथसङ्कुलं लङ्काभरणमित्येव सोमन्यत महाकपिः चचार हनुमांस्तत्र रावणस्य समीपतः गृहाद्गृहं राक्षसानामुद्यानानि च सर्वशः वीक्षमाणोऽप्यसन्त्रस्तः प्रासादांश्च चचारसः अवप्लुत्य महावेगः प्रहस्तस्य निवेशनं ततोऽन्यत्पुप्लुवे वेश्म महापार्श्वस्य वीर्यवान् अथ मेघप्रतीकाशं कुम्भकर्णनिवेशनं विभीषणस्य च तथा पुप्लुवे स महाकपिः महोदरस्य च तथा विरूपाक्षस्य चैव हि विद्युज्जिह्वस्य भवनं विद्युन्मालेस्तथैव च वज्रधंष्ट्रस्य च तथा पुप्लुवे स महाकपिः शुकस्य च महावेगः सारणस्य च धीमतः तथा चेन्द्रजितो वेश्म जगामहरियूथपः जम्बुमाले सुमालेश्च जगामहरिसत्तमः रश्मिकेतोश्च भवनं सूर्यशत्रोस्तथैव च वज्रकायस्य च तथा पुप्लुवे स महाकपिः
धूम्राक्षस्याथ सम्पातेर्भवनं मारुतात्मजः विद्युद्रूपस्य भीमस्य घनस्य विघणस्य च शुकनाभस्य चक्रस्य शठस्य कपटस्य च ह्रस्वकर्णस्य दंष्ट्रस्य लोमशस्य च रक्षसः युद्धोन्मत्तस्य मत्तस्य ध्वजग्रीवस्य सादिनः विद्युज्जिह्वाद्विजिह्वानां तथा हस्तिमुखस्य च करालस्य पिशाचस्य शोणिताक्षस्य चैव हि प्लवमानक्रमेणैव हनुमान् मारुतात्मजः तेषु तेषु महार्हेषु भवनेषु महायशाः तेषां वृद्धिमतां वृद्धिं ददर्श स महाकपिः सर्वेषां समतिक्रम्य भवनानि समन्ततः आससादाथ लक्ष्मीवान् राक्षसेन्द्रनिवेशनं रावणस्योपशायिन्यो ददर्श हरिसत्तमः विचरन् हरिशार्दूलो राक्षसीर्विकृतेक्षणाः शूलमुद्गरहस्तांश्च शक्तितोमरधारिणः ददर्श विविधान् गुल्मांस्तस्य रक्षः पतेर्गृहे राक्षसांश्च महाकायान् नानाप्रहरणोद्यतान् रक्तान् श्वेतान् सितांश्चापि हरींश्चापि महाजवान् कुलीनान् रूपसम्पन्नान् गजान् परगजारुजान् शिक्षितान् गजशिक्षायामैरावत समान्युधि निहन्तॄन् परसैन्यानां गृहे तस्मिन् ददर्श सः क्षरतश्च यथा मेघान् स्रवतश्च यथा गिरीन् मेघस्तनितनिर्घोषान् दुर्दर्शान् समरे परैः सहस्रं वाहिनीस्तत्र जाम्बूनदपरिष्कृताः हेमजालैरविच्छिन्नाः तरुणादित्यसन्निभाः ददर्श राक्षसेन्द्रस्य रावणस्य निवेशने शिबिका विविधाकाराः स कपिर्मारुतात्मजः लतागृहाणि चित्राणि चित्रशालागृहाणि च क्रीडागृहाणि चान्यानि दारुपर्वतकानि च कामस्य गृहकं रम्यं दिवागृहकमेव च ददर्श राक्षसेन्द्रस्य रावणस्य निवेशने समन्दरसमप्रख्यं मयूरस्थानसङ्कुलम् ध्वजयष्टिभिराकीर्णं ददर्श भवनोत्तमम् अनन्तरत्ननिचयं निधिजालं समन्ततः धीरनिष्ठितकर्माङ्गं गृहं भूतपतेरिव अर्चिर्भिश्चापि रत्नानां तेजसा रावणस्य च विरराज च तद्वेश्म रश्मिवानिव रश्मिभिः जाम्बूनदमयान्येव शयनान्यासनानि च भाजनानि स शुभ्राणि ददर्श हरियूथपः मध्वासवकृतक्लेदं मणिभाजनसङ्कुलं मनोरममसम्बाधं कुबेरभवनं यथा नूपुराणां च घोषेण काञ्चीनां निस्वनेन च मृदङ्गलतनिर्घोषैः घोषवद्भिर्विनादितं प्रासादसङ्घातयुतं स्त्रीरत्नशतसङ्कुलं सुव्यूढकक्ष्यं हनुमान् प्रविवेशमहागृहम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे षष्ठः सर्गः जानकीकान्तस्मरणं जय जय राम राम आञ्जनेयस्वामी की जय सद्गुरुनाथ महाराज की जय।